श्रीगणेशाय नमः। श्रीराधाकृपाकटाक्षस्तोत्रम्। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि ब्रजेन्द्रभानुनन्दिनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रबालबालपल्लव प्रभारुणाङ्घ्रिको कोमले वराभयस्फुरन्कर प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनङ्गरङ्गमङ्गलप्रसङ्ग मङ्गरभ्रुवां सबिभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृतं प्रतीति नन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनं निरन्तरं वशीकृत। तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभाप्रास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चर चकोरसावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मदोन्मदातियौवने प्रमोदमान मण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकृष्णराज्ये कामकेलिकोवदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अशेषहावभावधीरहीर हारभूषुते प्रभूतशातकुम्भकुम्भकुम्भि कुम्भस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मृणालवालवल्लरी तरङ्गरङ्गदौर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलन् मिलन् मनोजमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। सुवर्णं नालिकान्विचित त्रिरेखकम्बुकण्ठगे त्रिसूक्तमङ्गलीगुणत्रिरत्नदीप्तिदिवि सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम्। नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्न किङ्किणीकलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिकावरोहशोभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनेक मन्त्रनादमञ्जुनूपुरारवस्थलत्समाजराजहंसवंसनिक्वणाति गौरवे विलोलहेमवल्लरी विडिम्बचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। अनन्तकोटिविष्णुलोक नम्रपद्मजार्चिते हिमाद्रिजा पुलोमजा विरञ्चिजा वरप्रदे अपार रिद्धिसिद्धि दिग्धे सत्पदाङ्गलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम्। मखेश्वरी क्रियेश्वरी स्वदेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमस्तुते। इति ममाद्भुतं स्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं। भवेत्तदैव सञ्चित त्रिरूपकर्मनाशनं लभेत्तदा व्रजेन्द्रसूनुमण्डलप्रवेशनं। कदा करिष्यसि मां कृपाकटाक्षभाजनं। कदा करिष्यसि मां कृपाकटाक्षभाजनं। कदा करिष्यसि मां कृपाकटाक्षभाजनं। कदा करिष्यसि मां कृपाकटाक्षभाजनं। लाइक सब्सक्राइब कमेंट ज़रूर करिए।